श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामाया नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्ध विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीं। आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितम्। श्रीदुर्गाधनदामन्ना पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरी बाला मबला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गी सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाधि मन्त्रसिद्धिरनुत्तमा। जाग्रति सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषिताम्। हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्धा विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्या माद्यानाथकृपूजितम्। श्रीदुर्गाधनदामन्ना पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरी बाला मबला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गी सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाधि मन्त्रसिद्धिरनुत्तमा। जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषिताम्। हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्धा विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्या माद्यानाथकृपूजितम्। श्रीदुर्गा धनदामन्ना पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरी बाला मबला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गी सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाधि मन्त्रसिद्धिरनुत्तमा। जाग्रति सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामाया नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्ध विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीं। आद्या माद्यगुरोराद्या माद्यानाथकृपोजितम्। श्रीदुर्गाधनदामन्न पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरी बालामबलागणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियाम्। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीसुरसुन्दरीं षोडशीं विजयां भीमां धूम्रा च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जाग्रति सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामाया नमामि ब्रह्मपूजितां सिद्धा सिद्धेश्वरी सिद्ध विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं विश्वेश्वरी महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यानाथकृपूजितम्। श्रीदुर्गाधनदामन्न पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरी बालामबलागणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियाम्। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रा च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाधि मन्त्रसिद्धिरनुत्तमा जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामाया नमामि ब्रह्मपूजितां सिद्धा सिद्धेश्वरी सिद्ध विद्याधर गुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं विश्वेश्वरी महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितम्। श्रीदुर्गाधनदामन्न पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरी बाला मबला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियाम्। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीसुरसुन्दरीं षोडशीं विजयां भीमां धूम्रा च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमयाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धा सिद्धेश्वरी सिद्ध विद्याधर गुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं विश्वेश्वरी महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यानाथकृपूजितं श्रीदुर्गाधनदामन्न पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरी बाला मबला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम्। अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीसुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीम्। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाधि मन्त्रसिद्धिरनुत्तमा। जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामाया नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्ध विद्याधर गुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीं। आद्या माद्यगुरोराद्या माद्यानाथप्रपूजितं। श्रीदुर्गाधनदामन्न पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरी बाला मबला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गी सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं। पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमयाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामाया नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्ध विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणामामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीं। आद्या माद्यगुरोराद्या माद्यानाथप्रपूजितं। श्रीदुर्गाधनदामन्न पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरी बाला मबला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरीं। महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं। कमलां छिन्नमस्तां च मातङ्गी सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमयाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डि चण्डमुण्डविनाशिनि। नमस्ते कालिके काल महाभयविनाशिनि। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषिताम्। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां। हरिप्रियां महामाया नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्ध विद्याधरगुणैर्युतां। मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीं। आद्यामाद्यगुरोराद्या माद्यानाथकृपूजितम्। श्रीदुर्गाधनदामन्न पूर्णा पद्मासुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरी बाला मबला गणभूषितां। शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां। सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरीं। महेशभक्तां महिषीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं। कमलां छिन्नमस्तां च मातङ्गी सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं। पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे। शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा। निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जाग्रति सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डि चण्डमुण्डविनाशिनि। नमस्ते कालिके काल महाभयविनाशिनि। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषिताम्। हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्धा विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणामामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितम्। श्रीदुर्गाधनदामन्ना पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरी बाला मबला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गी सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाधि मन्त्रसिद्धिरनुत्तमा। जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषिताम्। हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्धा विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि। सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणामामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीं। आद्यामाद्यगुरोराद्या माद्यानाथकृपूजितम्। श्रीदुर्गाधनदामन्ना पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरी बाला मबला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं। कमलां छिन्नमस्तां च मातङ्गी सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाधि मन्त्रसिद्धिरनुत्तमा। जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषितां। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां। हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्धा विद्याधरगुणैर्युतां। मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्रतारामुग्रगणयुतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीम्। आद्या माद्यगुरोराद्या माद्यानाथकृपूजितम्। श्रीदुर्गा धनदामन्न पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरी बाला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियाम्। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीसुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं बवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाधि मन्त्रसिद्धिरनुत्तमा। जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धा सिद्धेश्वरी सिद्धा विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्र तारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणामामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं। विश्वेश्वरी महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्या माद्यानाथकृपूजितम्। श्रीदुर्गा धनदामन्न पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरी बाला मबलागणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियाम्। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीसुरसुन्दरीं षोडशीं विजयां भीमां धूम्रा च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाधि मन्त्रसिद्धिरनुत्तमा जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धा सिद्धेश्वरी सिद्धा विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्र तारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं विश्वेश्वरी महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितं श्रीदुर्गाधनदामन्ना पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरी बाला मबलागणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियाम्। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीसुरसुन्दरीं षोडशीं विजयां भीमां धूम्रा च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमयाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी। श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगद्भोक्षकरीं विद्या जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धा सिद्धेश्वरी सिद्धा विद्याधरगुणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणयुतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं स्वार्थसाधिनीं विश्वेश्वरी महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितं श्रीदुर्गाधनदामन्न पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरी बाला मबला गणभूषितां शिवदूतीं शवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां महिषीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरवमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासं मट्टहासं प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीसुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रा च बगलामुखीम्। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं भवरारोहे स्तोत्रं सिद्धिकरं क्रियां पठित्वा मोक्षमां प्रोति सत्यं वे गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशीगते स्तोत्रं पठित्वा मोक्षमां ब्रूयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाधिशङ्करी। चतुर्दशां नशाभागे शनि भौमे दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमया ब्रूयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जाग्रते सततं चण्डी स्तोत्रपाठात् भुजङ्गिनी।